एकादशस्कन्धे अथैकोनविंशोऽध्यायः 19th chapter रागं वलशि श्रीभगवानुवाच यो विद्याश्रुतसम्पन्नात्ववानानुमानिकः मायामात्रमिदं ज्ञात्वा ज्ञानं च मयि सन्न्यसेत् ज्ञानिनः त्वहमेविष्टः स्वार्थो हेतुश्च सम्मदः स्वर्गश्चैवापवर्गश्च नान्योऽर्थो मदृते प्रियः ज्ञानविज्ञानसंसिद्धाः पदं श्रेष्ठं विदुर्लभ ज्ञानी प्रियतमो त्वमे ज्ञानेनासु विवर्तिवान् तपस्तीर्थं जपोदानं पवित्राणि च स्नानं कुर्वन्ति तां सिद्धिं या ज्ञानकलया कृता तस्मात् ज्ञानेन सहितं ज्ञात्वा स्वात्मानम् उद्धवा ज्ञानविज्ञानसम्पन्नः भज मां भक्तिभावितः ज्ञानविज्ञानयज्ञेन मामिष्ट्वा आत्मानमात्मनि सर्वयज्ञपतिं मां वै संसिद्धिं मुनयो गमन् त्वयि उद्धवाश्रयति यस्त्रिविधो विकारः मायान्तरा आपतति नाध्यपवर्गयोर्यत् जन्मादयोऽस्य यदमीतव तस्य किं स्युः आद्यन्तयोर्यदसतोऽस्ति तदेव मध्ये उद्धव उवाच ज्ञानं विशुद्धं विपुलं यतैतद्वैराग्यविज्ञानयुतं पुराणम् आख्याहि विश्वेश्वर विश्वमूर्ते तद्भक्तियोगं च महद्विमृग्यम् तापत्रयेनाभिगतस्य घोरे सन्तप्यमानस्य भवाध्वनीश पश्यामि नान्यच्छलनं तवाङ्घ्रिद्वन्द्वातपत्रात् अमृताभिवर्षात् दष्टं जनं सम्पतितं विलेऽस्मिन् कालाहिना क्षुद्रसुखोरुदर्शम् समुद्धरेणं कृपयापवर्ग्यैः पशोभिरासिच्य महानुभाव श्रीभगवानुवाच इत्थमे तत्पुरा राजा भीष्मं धर्मभृताम्बरम् अजातशत्रुः पप्रच्छ सर्वेषां योऽनुशृण्वताम् निवृत्ते भारते युद्धे सुहृन्निधनविह्वलः श्रुत्वा धर्मान् बहून् पश्चान् मोक्षधर्मान् अपृच्छत् तानहं ते अभिदास्यामि देवव्रजमुखाच्युतान् ज्ञानवैराग्यविज्ञान श्रद्धा भक्ति उपबृंहितान् नवैकादश पञ्चत्रीन् भावान् भूतेषु येन वै इच्छेतादैकमप्येषु तज्ज्ञानं मम निश्चितम् एतदेव हि विज्ञानं न तथैकेन येन यत् स्थित्युत्पत्त्यप्ययान् पश्येत् भावानां त्रिगुणात्मनाम् आदौ अन्ते च मध्ये च सृज्यात् सृज्यं यदन्वियात् पुनः तत् प्रतिसङ्क्रामे यच्छिष्ये तदेव सत् श्रुतिः प्रत्यक्षमेदिह्यम् अनुमानं चतुष्टयम् प्रमाणेषु अनवस्थानात् विकल्पात् स विरज्यते कर्मणा परिणामित्वात् आविरिञ्च्यादमङ्गलम् विपश्चिन्नश्वरं पश्येददृष्टमपि सृष्टवत् भक्तियोगः पुरैवोक्तः प्रीयमाणाय तेन पुनश्च कथयिष्यामि मद्भक्तेः कारणं परं श्रद्धामृतकथायाम् मे शश्वन्मदनुकीर्तनम् परिदिष्टा च पूजायां स्तुतिभिः स्तवनं मम आदरः परिचर्यायां सर्वाङ्गैः अभिवन्दनम् मद्भक्तपूजाभ्यधिका सर्वभूतेषु मन्मतिः मदर्थेषु अङ्गचेष्टा च वचसा मद्गुणेरनम् मयि अर्पणं च मनसः सर्वकामविवर्जनम् मदर्थेऽर्थपरित्यागः भोगस्य च सुखस्य च इष्टं दत्तं हुतं जप्तं मदर्थं यद्व्रतं तपः एवं धर्मैः मनुष्याणाम् उद्धवा आत्मनिवेदनात् मयि सञ्जायते भक्तिः पुण्योऽर्थोऽस्यावशिष्यते यदा आत्मनि अर्पितं चित्तं शान्तं सत्त्वा उपबृंहितं
धर्मं ज्ञानं स वैराग्यम् ऐश्वर्यं च अभिपद्यते यदर्पितं तद्विकल्पे इन्द्रियैः परिधावति तदस्वलं शासन्निष्ठं चित्तं विद्धि विपर्ययम् धर्मो मद्भक्तिकृत् प्रोक्तः ज्ञानं चैकात्यदर्शनम् गुणेषु असङ्गो वैराग्यम् ऐश्वर्यम् चारिमादयः उद्धव उवाच यमः कतिविधः प्रोक्तः नियमो वारिकर्षण कश्रमः कोधवः कृष्ण का तितिक्षा दितिः प्रभो किं दानं किं तपः शौर्यं किं सत्यं मृतम् उच्यते किं सत्यं मृतम् उच्यते कस्त्यागः किं धनं च इष्टं को यज्ञः का च दक्षिणा पुंसः किं स्विद्बलं श्रीमत् भगोलाभश्च केशव का विद्या ह्रीः पराका श्रीः किं सुखं दुःखमेव च कः पण्डितः कश्च मूर्खः कः पन्था उत्पतश्च कः कस्वर्गो नरकः वा त्रिको बन्धुरुतः किं गृहम् क आद्यः को दरिद्रो वा कृपणः क ईश्वरः एतान् प्रश्नान् मम ब्रूहि विपरीतांश्च सत्पते श्रीभगवानुवाच अहिंसा सत्यमस्तेयम् असङ्गो ह्रीरसञ्जयः आस्तिक्यं ब्रह्मचर्यं च मौनं स्थैर्यं क्षमा भयम् शौचं जपस्तपो होमः श्रद्धा आतिथ्यं मदर्चनम् तीर्थाटनं परार्थेः तुष्टिः आचार्य सेवनम् एते यमास नियमा वयोः द्वादश स्मृताः पुंसामुपासितास्तात यथा कामं दुहन्तिः शमो मन्निष्ठता बुद्धेः दम इन्द्रिय संयमः तितिक्षा दुःख सम्मर्शो जिह्वोपस्थजयो धृतिः तन्नन्यास परं दानं कामत्यागस्तपस्मृतं स्वभाव विजय शौर्यं सत्यं च समदर्शनं ऋतं स सुहृदावाणी कविभिः परिकीर्तिता कर्मस्वसङ्गमः शौचं यागः संन्यास उच्यते धर्म इष्टं धनं नृणा यज्ञः अहं भगवत्तमः दक्षिणा ज्ञानसन्देशः प्राणायामः परं बलं भगोम ऐश्वरो भावः लाभो मद्भक्तिरुत्तमः विद्यात्मनिविदाबाधो जुगुप्सा ह्रीरकर्मसु श्रीगुणा नैरपेक्षाध्याः सुखं दुःख सुखात्ययः दुःखं काम सुखापेक्षा पंडितो बन्धमोक्षवित् मूर्खो देहादेहं बुद्धिः पन्थामन्निगमस्मृतः उत्पत्तिश्चित्तविक्षेपः स्वर्गः सत्त्वगुणोदयः नरकः दम्मनहुन्नाहो बन्धुर्गुरुरहं सखे गृहं शरीरं मानुष्यं गुणाढ्योहाढ्य उच्यते दरिद्रो यस्त्वमस्तु सुष्टः कृपणो योजितेन्द्रियः गुणेषु असक्तधीरीशो गुणसङ्गो विपर्ययः एत उद्धव ते प्रश्नाः सर्वे साधु निरूपिताः किं वर्णिते न बहुना लक्षणं गुणदोषयोः गुणदोषदृशिः दोषो गुणः तु भय वर्जितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे एकोनविंशोऽध्यायः श्री अरये नमः श्री अरये नमः श्री अरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।